श्रीशनैश्चरनामस्तुतिः। श्रीशनिरुवाच क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः।
सनश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि सनश्चरम् न मूर्खपुत्राय सनश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः सनश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि सनश्चरम् न मूर्खपुत्राय सनश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः सनश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि सनश्चरम् न मूर्खपुत्राय सनश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः सनश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि सनश्चरम् न मूर्खपुत्राय सनश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः सनश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि सनश्चरम् न मूर्खपुत्राय सनश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः सनश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि सनश्चरम् न मूर्खपुत्राय सनश्चराय निहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः सनश्चराय क्रूराय शुद्धबुद्धिप्रदायिने यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि सनश्चरम् न मूर्खपुत्राय सनश्चराय निहारवर्णाञ्चितमेचकाय
श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः। सनश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। न मूर्खपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय। श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। न मूर्खपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय। श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। न मूर्खपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय। श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। न मूर्खपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय। श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। न मूर्खपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय। श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजम् छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। न मूर्खपुत्राय शनैश्चराय निहारवर्णाञ्चितमेचकाय। श्रुत्वा रहस्यं भवकामदस्य फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। यो एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्रेऽपि न भविष्यति। इति श्री शनैश्चरनामस्तुतिः सम्पूर्णम्।